अथ श्रीदेव्यथर्वशीर्षम्। ॐ श्रीगणेशाय नमः। ॐ सर्वे वै देवा देवीम् उपतस्थुः कासि त्वं महादेवीति। सा ब्रवीत् अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यञ्चाशून्यञ्च अहम् आनन्द अनानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मणि द्वे ब्रह्मणि वेदितव्ये इति चाथर्वणी श्रुतिः। अहं पञ्चभूतानि अहं पञ्चतन्मात्राणि अहमखिलं जगत् वेदोऽहमवेदोऽहम् विद्याहमविद्याहम् अजाहमनजाहम् अधश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसुभिश्चरामि अहमादित्यैरुत विश्वदेवैः अहं मित्रावरुणोऽवुभौ बिभर्मि अहमिन्द्राग्नी अहमश्विनावुभौ अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमम् ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुव्रते अहं राष्ट्री सङ्गमनी वसूनाम् चिकितुषी प्रथमा यज्ञियानाम् अहं सुवे पितरमस्य मूर्धन्मम योनिरप्स्वन्तः समुद्रे य एवं वेद स देवीं सम्पदमाप्नोति। ते देवा अब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियता प्रणतास्मताम्। तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गान् देवीं शरणं प्रपद्यामहे असुरान्नाशयित्र्यै ते नमः। देवीं वाचमजनयन्त देवास्ताम् विश्वरूपाः पशवो वदन्ति। सा नो मन्द्रेषु मूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु। कालरात्रीं ब्रह्मस्तुताम् वैष्णवीं स्कन्दमातरम् सरस्वतीमदितिं दक्षदुहितरम् नमामः पावनां शिवाम्। महालक्ष्म्यै च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्ह्यजनिष्टदक्षया दुहिता तव तान् देवा अन्वजायन्त भद्रा अमृतबन्धवः। कामो योनिः वज्रपाणिर्गुहा ह सा मातरिश्वाभ्रमिन्द्रः। पुनर्गुहा सकला मायया चापृथक् क्लेशा विश्वमातादिविद्याः। एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधनुर्बाणधरा एषा श्रीमहाविद्या। य एवं वेद स शोकन्तरति। नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः। सैषा वैष्णवी अष्टौ वसवः सैवैकादशरुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा असोमपाश्च। सैषा यातुधाना असुरा रक्षांसि पिशाच यक्षसिद्धाः। सैषा सत्त्वरजस्तमांसि सैषा ब्रह्मविष्णुरुद्ररूपिणी। सैषा। सैषा प्रजापति इन्द्रमनवः। सैषा ग्रहनक्षत्रज्योतिःकला काष्ठादिविश्वरूपिणी। तामहं प्रणौमि नित्यम्। पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायिनीम् अनन्तां विजयां शुद्धां शरण्यां सर्वदां शिवाम्। वियदीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम्। एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः ध्यायन्ति ब्रह्मानन्दमया ज्ञानाम्बुराशयः। वाङ्मया ब्रह्मभुस्तस्मात् षष्ठवक्त्रसमन्वितम् सूर्यः अवामश्रोत्रबिन्दुसंयुक्तष्टात्तृतीयकम् नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चे नवार्णकोऽर्णः स्यात् महदानन्ददायकः। हृत्पुण्डरीकमध्यस्थाम् प्रातः सूर्यः समप्रभाम् पाशाङ्कुशधराम् सौम्याम् वरद अभयहस्तकाम् त्रिनेत्राम् रक्तवसनाम् भक्तकामदुघाम् भजे। नमामि त्वाम् महादेवि महाभयविनाशिनि महादारिद्र्यशमनि महाकारुण्यरूपिणि। यस्याः स्वरूपम् ब्रह्मादयो न जानन्ति तस्मादुच्यते अज्ञेया। यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता। यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या। यस्या जननं नोपलक्ष्यते तस्मादुच्यते अजा। एकैव सर्वत्र वर्तते तस्मादुच्यते एका। एकैव विश्वरूपिणी तस्मादुच्यतेऽनेका। अत एव उच्यते अज्ञेया अनन्ता अलक्ष्या अजा एका अनेका। मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी। यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता। तान् दुर्गान् दुर्गमान् देवीन् दुराचारविघातिनीम् नमामि भवभीतोऽहम् संसारार्णवतारिणीम्। इदमथर्वशीर्षं योऽधीते स पञ्च अथर्वशीर्ष जपफलमाप्नोति। इदमथर्वशीर्षमज्ञात्वा योऽर्चां स्थापयति शतलक्षं प्रजप्त्वापि नार्चाशुद्धिं च विन्दति। शतमष्टोत्तरं चास्य पुरश्चर्या विधिस्मृतः। दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते। महादुर्गाणि तरति महादेव्या प्रसादतः। सायमधीयानो दिवसकृतं पापं नाशयति। प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रायुञ्जानो पापो भवति। निशीथे तुरीयसन्ध्यायां जप्त्वा वाक्सिद्धिर्भवति। नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति। प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति। भौमाश्विन्यां महादेवी सन्निधौ जप्त्वा महामृत्युन्तरति। स महामृत्युन्तरति य एवं वेद इत्युपनिषत्। इति श्रीदेव्यथर्वशीर्षं सम्पूर्णम्।